खातव्यवहारे करणसूत्रं दृष्टवन्तः। अद्य वयं सूचिखातादिके खातफलानयनाय करणसूत्रं दर्शयामः। चेत् तत्र पूर्वम् उदाहरणं स्वीकुर्मः। मुखे दशद्वादशहस्ततुल्यं विस्तारदेवेन्दुतले तदर्धं सखे सप्तकरश्च वेधः काकातसंख्या वद तत्र वाक्याम्। मुखे एवं कश्चन खातः अस्ति। तत्र किमस्ति मुखे द्वादशहस्ततुल्यं विस्तारदीर्घं तथा तले तदर्धं द्वादशानामर्धं 6 5 चेत् यस्याः सखे सप्तकर्षः वेदः एवं यः वेदः भवति सः सप्त अस्ति चेत् खातसंख्या का इति प्रश्नः अस्ति। सूत्रं वदति मुखजतलजतद्युतिक्षेत्रफलैक्यमृतं षड्भिः क्षेत्रफलं सममेतद्वेदगुणं घनफलं स्पष्टं समखातफलत्रंशाः सूचिखाते फलं भवति। मुखजक्षेत्रफलं द्वयोः घातेन समानम् अस्ति। तत्र एतत् क्षेत्रफलं मुखजतलज तद्युतिक्षेत्रफलैक्यम् एतद्युति नाम अत्र 18 एव अत्र 15 एवं घातः क्रियते चेत् तद्युतिक्षेत्रफलैक्यं कथ्यते। तत्र अस्माभिः घातः कृत्वा लभ्यते 18 एतावत् लभ्यते। तद्युति एतेषां युतिः कार्याणां तद्युतिक्षेत्रफलैक्यं हृतं षड्भिः हृतं क्षेत्रफलं सममेतत् एतत् समं क्षेत्रफलम् एतद्वेदगुणं वेदः सप्तम् घनफलं स्पष्टं घनफलं भवति। समखातफलत्रंशः सूचिखाते फलं भवति। द्वितीयम् उदाहरणं सः वदति खाते धतिगमकरतुल्यचतुर्भुजे च किं स्यात् फलं नवमितः किल यत्र वेदः वृत्ते तथैव दशविस्तृति पञ्चवेदे सूचीफलं वदतयोश्च पृथक् तत्र सा वदति तिग्म नाम 12 करतुल्यचतुर्भुजे फलं किं स्यात् नवमितः किल यत्र वेदः। तत्र खातः अस्ति वेदः यत्र अस्ति 9 तत्र फलं किं स्यात् वृत्ते तथैव एकस्मिन् वृत्ते 10 विस्तृति
तथा पञ्चवेदे वेदः सूचीफलं वद तयोश्च पृथक् तयोः पृथक् पृथक् मे सूचीफलं वद। तत्र पूर्वमस्य सूचीफलं साधयामः तथा वदति समखातफलं तत्र नवगृहीतं तथैव पश्यामः समखातफलत्रयंशः अस्य त्रयंशः सूचिखाते फलं भवति सूचिखाते फलं स्यात् इति। तदस्माकम् अस्य सूचिखातफलं लब्धम्। अस्य कथं साधनीयम्? अस्य क्षेत्रफलं प्रकारान्तरेण दृष्टमासीत् रुद्राहते शक्नुते वासितेन व्यासस्य वर्गे रुद्राहते शक्रहते संव्यवहारयोग्यं स्थूलं फलं साधयामि। वेदगुणं त्रयंश इत्यनेन अत्र एकविंशतिः इति अस्माकम् अस्य सूचिफलं च लब्धम्। चेत् पुनः एकवारं पश्यामः। मुखजतलजतद्विधिक्षेत्रफलैक्यावृतं षड्भिः क्षेत्रफलं सममेतद्वेदगुणं घनफलं स्पष्टं समखातफलत्रंशः सूचिखाते फलं भवति। तत्र मुखज तद्विधिक्षेत्रफलैक्यं षड्भिः कृतं तथा क्षेत्रफलं सममेतद्वेदगुणं घनफलं स्पष्टम्। एतत् समक्षेत्रफलं वेदेन गुणितं घनफलं स्पष्टं घनफलं भवति। समखातफलस्य त्रयंशः सूचिखाते फलं भवति। तर्हि अद्य अस्माकं खातव्यवहारः समाप्तः। अग्रिमपर्याये वयं नूतनं प्रकरणं प्रारयिष्यामः। नमो नमः।